गणेशग्रहनक्षत्र योगिनी राशिरूपिणीं देवीं मन्त्रमयीं नौमि मातृकां पीठरूपिणी। प्रणमामि महादेवीं मातृकां परमेश्वरीं कालहल्लोहलोल्लोलकलनाशमकारिणी। यदक्षर्यैकमात्रेऽपि संसिद्धे स्पर्धते नरः रविताक्षेन्दुकन्दर्प शङ्करानलविष्णुभिः। यदक्षरशशिर्ज्योत्स्नमण्डितं भुवनत्रयं वन्दे सर्वेश्वरीं देवीं महाश्रीसिद्धमातृकां। यदक्षरमहासूत्रप्रोतमेतजगत्त्रयं ब्रह्माण्डादिकटाहान्तं तां वन्दे सिद्धमातृकां। यदेकदशमाधारं बीजं कोणत्रयोद्भवं ब्रह्माण्डादिकटाहान्तं जगदत्यापि दृश्यते। अकचादितटोन्नद्द पयशाक्षरवर्गिणीं ज्येष्ठाङ्गबाहुपादाग्लमध्यस्वान्तनिवासिनीं तामीकारक्षरोद्धारां सारात् सारां परात्परां। प्रणमामि महादेवीं परमानन्दरूपिणीम् अद्यापि यस्या जानन्ति न मनागपि देवताः केयं कस्मात् क्व केनेति स्वरूपा रूपभावनां वन्दे तामहमक्षयां क्षकाराक्षररूपिणीं देवीं कुलकल्लोलोलास प्रोलसन्तीं परां शिवां वर्गानुक्रमयोगेन यस्य मात्र अष्टकं स्थितं वन्दे तामष्टवर्गोत्तम महासिद्ध्य अष्टकेश्वरीं। कामपूर्णजकाराख्य श्रीपीठान्तरनिवासिनीं चतुराज्ञकोशभूतां नौमि श्रीत्रिपुरामहम् इति 12 श्लोकैस्तवनं सर्वसिद्धिकृत् देव्यास्त्वखण्डरूपायः स्तवनं तव तद्यतः।